स्वामिये शरणमय्यप्पा। श्री हरिहरपुत्र अष्टोत्तरशतनामावली। ॐ महाशास्त्रे नमः। ॐ विश्वशास्त्रे नमः। ॐ लोकशास्त्रे नमः। ॐ धर्मशास्त्रे नमः। ॐ वेदशास्त्रे नमः। ॐ कालशस्त्रे नमः। ॐ गजाधिपाय नमः। ॐ गजारूढाय नमः। ॐ गणाध्यक्षाय नमः। ॐ व्याघ्रारूढाय नमः। ॐ महाद्युतये नमः। ॐ गोप्त्रे नमः। ॐ गीर्वाणसंसेव्याय नमः। ॐ गतातङ्काय नमः। ॐ गणाग्रण्ये नमः। ॐ ऋग्वेदरूपाय नमः। ॐ नक्षत्राय नमः। ॐ चन्द्ररूपाय नमः। ॐ बलाहकाय नमः। ॐ दुर्वाश्यामाय नमः। ॐ महारूपाय नमः। ॐ क्रूरदृष्टये नमः। ॐ अनामयाय नमः। ॐ त्रिनेत्राय नमः। ॐ उत्पलकराय नमः। ॐ कालहन्त्रे नमः। ॐ नराधिपाय नमः। ॐ खण्डेन्दुमौळितनयाय नमः। ॐ कल्हारकुसुमप्रियाय नमः। ॐ मदनाय नमः। ॐ माधवसुताय नमः। ॐ मन्दारकुसुमार्चिताय नमः। ॐ महाबलाय नमः। ॐ महोत्साहाय नमः। ॐ महापापविनाशनाय नमः। ॐ महाशूराय नमः। ॐ महाधीराय नमः। ॐ महासर्वविभूषणाय नमः। ॐ असिहस्ताय नमः। ॐ शरधराय नमः। ॐ हालाहलधरात्मजाय नमः। ॐ अर्जुनेशाय नमः। ॐ अग्निनयनाय नमः। ॐ अनङ्गमदनातुराय नमः। ॐ दुष्टग्रहाधिपाय नमः। ॐ श्रीदाय नमः। ॐ शिष्टरक्षणदीक्षिताय नमः। ॐ कस्तूरितिलकाय नमः। ॐ राजशेखराय नमः। ॐ राजसत्तमाय नमः। ॐ राजराजार्चिताय नमः। ॐ विष्णुपुत्राय नमः। ॐ वनजनाधिपाय नमः। ॐ वर्चस्कराय नमः। ॐ वररुचये नमः। ॐ वरदाय नमः। ॐ वायुवाहनाय नमः। ॐ वज्रकायाय नमः। ॐ खड्गपाणये नमः। ॐ वज्रहस्ताय नमः। ॐ बलोद्धताय नमः। ॐ त्रिलोकज्ञाय नमः। ॐ अतिबलाय नमः। ॐ पुष्कलाय नमः। ॐ वृत्तपावनाय नमः। ॐ पूर्णाधवाय नमः। ॐ पुष्कलेशाय नमः। ॐ पाशहस्ताय नमः। ॐ भयापहाय नमः। ॐ फट्काररूपाय नमः। ॐ पापघ्नाय नमः। ॐ पाषण्डरुधिराशनाय नमः। ॐ पञ्चपाण्डवसन्त्रात्रे नमः। ॐ परपञ्चाक्षराश्रिताय नमः। ॐ पञ्चवक्त्रसुताय नमः। ॐ पूज्याय नमः। ॐ पण्डिताय नमः। ॐ परमेश्वराय नमः। ॐ भवतापप्रशमनाय नमः। ॐ भक्ताभीष्टप्रदायकाय नमः। ॐ कवये नमः। ॐ कवीनामधिपाय नमः। ॐ कृपाळवे नमः। ॐ क्लेशनाशनाय नमः। ॐ समाय नमः। ॐ अरूपाय नमः। ॐ सेनान्ये नमः। ॐ भक्तसम्पत्प्रदायकाय नमः। ॐ व्याघ्रचर्मधराय नमः। ॐ शूलिने नमः। ॐ कपालिने नमः। ॐ वेणुवादनाय नमः। ॐ कम्बुकण्ठाय नमः। ॐ कलरवाय नमः। ॐ किरीटादिविभूषणाय नमः। ॐ घूर्जटाय नमः। ॐ वीरनिलयाय नमः। ॐ वीराय नमः। ॐ वीरेन्दुवन्दिताय नमः। ॐ विश्वरूपाय नमः। ॐ वृषपतये नमः। ॐ विविधार्थफलप्रदाय नमः। ॐ दीर्घनासाय नमः। ॐ महाबाहवे नमः। ॐ चतुर्बाहवे नमः। ॐ जटाधराय नमः। ॐ सनकादिमुनिश्रेष्ठस्तुत्याय नमः। ॐ हरिहरात्मजाय नमः। इति श्री हरिहरपुत्र अष्टोत्तरशतनामावळि सम्पूर्णम्। स्वामिये शरणमय्यप्पा।